अथ 55 सर्गः। ततस्तानाकुलान् दृष्ट्वा विश्वामित्रास्त्रमोहितान् वसिष्ठश्चोदयामास कामधुक्सृजयो गतः। तस्याहुङ्कारतो जाताः काम्बोजारविसन्निभाः ऊधसश्चाथ सम्भूता बर्बराः शस्त्रपाणयः योनिदेशाच्च यवनाः शकृद्देशाच्छकाः स्मृताः रोमकूपेषु म्लेच्छाश्च हारीताः सकिरातकाः तैस्तन्निषोदितम् सर्वम् विश्वामित्रस्य तत्क्षणात् सपदातिगजम् साश्वम् सरथम् रघुनन्दन दृष्ट्वा निषूदितम् सैन्यम् वसिष्ठेन महात्मना विश्वामित्रसुतानाम् तु 100 नानाविधायुधम् अभ्यधावत्सु सङ्क्रुद्धम् वसिष्ठम् जपताम् वरम् हुङ्कारेणैव तान् सर्वान् निर्ददाह महान् ऋषिः ते साश्वरथपादाता वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुतास्तथा दृष्ट्वा विनाशितान् सर्वान् बलम् च सुमहायशाः सव्रीडम् चिन्तयाविष्टो विश्वामित्रो भवत्तदा समुद्र इव निर्वेगो भग्नदंष्ट्र इवोरगः उपरक्त इवादित्यः सद्यो निष्प्रभताङ्गतः हतपुत्रबलो दीनो लूनपक्ष इव द्विजः हत सर्वबलोत्साहो निर्वेदम् समपद्यत सपुत्रमेकम् राज्याय पालयेति नियुज्य च पृथिवीम् क्षत्रधर्मेण वनमेवाभ्यपद्यत स गत्वा हिमवत्पार्श्वे किन्नरोरगसेवितम् महादेवप्रसादार्थम् तपस्तेपे महातपाः केनचित्वथ कालेन देवेशो वृषभध्वजः दर्शयामास वरदो विश्वामित्रम् महामुनिम् किमर्थम् तप्यसे राजन् ब्रूहि यत्ते विवक्षितम् वरदोऽस्मि वरो यस्ते काङ्क्षितः सोऽभिधीयताम् एवमुक्तस्तु देवेन विश्वामित्रो महातपाः प्रणिपत्य महादेवम् विश्वामित्रो ब्रवीदिदम् यदि तुष्टो महादेव धनुर्वेदो ममानघ साङ्गोपाङ्गोपनिषदः सरहस्यः प्रदीयताम् यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षस्व प्रतिभान्तु ममानघ तव प्रसादाद्भवतु देवदेव ममेप्सितम् एवमस्त्विति देवेशो वाक्यमुक्त्वा गतस्तदा प्राप्य चास्त्राणि देवेशाद्विश्वामित्रो महाबलः दर्पेण महता युक्तो दर्पपूर्णो भवत्तदा विवर्धमानो वीर्येण समुद्र इव पर्वणि हतम् मेनेतदा राम वसिष्ठमृषिसत्तमम् ततो गत्वाश्रमपदम् मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनम् नाम निर्दग्धम् चास्त्रतेजसा उदीर्यमाणमस्त्रम् तद्विश्वामित्रस्य धीमतः दृष्ट्वा विप्रद्रुता भीता मुनयः शतशो दिशः वसिष्ठस्य च ये शिष्या ये च वै मृगपक्षिणः विद्रवन्ति भयाद्भीता नानादिभ्यः सहस्रशः वसिष्ठस्याश्रमपदम् शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दमासीदीरेण सन्निभम् वदतो वै वसिष्ठस्य माभैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयम् नीहारमिव भास्करः एवमुक्त्वा महातेजा वसिष्ठो जपताम् वरः विश्वामित्रम् तदा वाक्यम् सरोषमिदमब्रवीत् आश्रमम् चिरसंवृद्धम् यद्विनाशितवानसि दुराचारो हि यन्मूढस्तस्मात् त्वम् न भविष्यसि इत्युक्त्वा परमक्रुद्धो दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निर्यमदण्डमिवापरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 55 सर्गः।